भूतात्थिता लोकामकल्पयन् तदीयं वस्तु गोविन्द नारायण तुभ्यमेव समर्पयेत गृहाण सम्मुखो भूत्वा प्रसीद परमेश्वरः यत्पुरुषेण विकादेवा यज्ञमतन्वतन्वसन्तोष्यासेदाज्यं मा ग्रीष्मदमा शरद्धभिः तस्माद् ज्ञासर्भूतारिषा सामान्य यज्ञिरे छन्दा गुंसि यज्ञिरे तस्माद् जायतः। फिर जल घुमा दे। मध्ये उत्तरापोषणम् आचमनीयं जलं समर्पयामि यत्पुरुषेण विखादेवा यज्ञमतन्वतन्वसन्तोष्यासेदाज्यं मा ग्रीष्मदमा शरदधभिः पूगीफलं महादेव्यं नागवल्लीदलैर्युक्तं एलादिशोर्णसमायुक्त ताम्बूलं प्रतिगृह्यतां ॐ हिरण्यगर्भः समभरताग्रे भूतस्य जातः पतिरेकाशेषदाधार पृथ्वी धामुते माँ कृष्मय देवाय हविषा विधेयं हाथ जोड़ प्रार्थना। विघ्नेश्वराय वरदाय सरप्रियाय लंबोदराय सकलाय जगद्दिताय नागाननाय श्रुतियज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। भक्तार्तिनाशाय पराय गणेश्वराय सर्वेश्वराय शुभदाय सुरेश्वराय विद्याधराय विकटाय च वामनाय भक्तप्रसन्नवरदाय नमो नमस्ते स्फटिकाप्रभाय सुतेशहाराय सुमङ्गलाय सुपाशहस्ताय जशासनाथाय जलाधिनाथाय नमो नमस्ते। आपां पतये नमः वरुणाय नमः प्रार्थना पूर्वक नमस्कारं करोमि। जोड़ा। हरिः ओं श्रीगणेशायै नमः। व्यास उवाच एकदा नैमिष अरण्ये ऋष्यासनकादयाः पाप्रयच्छुः मुनयः सर्वेषु तं पौराणिकं खलु ऋष्यौचुः व्रतेन तपसा किं वा प्राप्तवाञ्छितं फलं तत्सर्वं श्रोतुमिच्छामः कथयस्य महामुने सूतोवाच नारदेनैव सम्पृष्टो भगवान् कमलापतेः सरसयथैवाह तस्य षडूर्ध्वं समाहिताः एकदा नारदो योगी परानुग्रहकाङ्क्षायाः परिटान् विविधान् लोकान् मृतलोकोपगताः ततो दृष्ट्वा जनान् सर्वान् नानाक्लेशसमान्वितान् नानायोनिसमुत्पन्नान् क्लिश्यमानान् स्वकर्मभिः केनोपयेनं चैतकं दुःखनाशो भवेत् ध्रुवं सञ्चिताय मनसाः विष्णुलोकं गस्तदाः तत्र नारायणं देवं शुक्लवर्णं चतुर्भुजं शङ्खचक्रगदापाद्य वनमालविभूषितं दृष्ट्वा तमदेव देवेशं सतोतुं समोचक्रमेः नारदुवाच नमो भङ्गमनसतीताय रूपानन्दशक्तैः आदिमध्यानन्तहीनाय निर्गुणाय गुणात्मनेः सर्वेषामादिभूताय भक्तानामार्तनाशिनेः श्रुत्वा स्तोत्रं ततो विष्णोः नारदं प्रतभाषयत। श्रीभगवानुवाच किमर्थं मागतोऽसि त्वं किं ते मनसि वर्तते कथयस्व महाभागः तत्सर्वं कथयामि ते। नारदुवाच मृत्युलोके जनाः सर्वे नानाक्लेशसमान्विताः नानायोनिसमुत्पन्नाः पाश्यन्ते पापकर्मभिः तत्कथं समन्वयनाथ लघुपायेन तदत श्रोतुमिच्छामि तत्सर्वं कृपास्ति यदि ते मयि। श्रीभगवान् उवाच साधु पृष्ट्वा तयावस्य लोकानुग्रहकाङ्क्षायाः यत्कृत्वा मुच्यते मोहात् तच्च शृणोष्यौ वदामि ते। व्रतमस्ति महत्पुण्यं स्वर्गे मृत्यो च दुर्लभं तप्सनेहन्मयः प्रकाशः कृते धुनाः सत्यनारायणस्यैव सैव व्रतं सम्यक् विधानताः कृत्वा साध्या सुखं भुक्त्वा परत्र मोक्षमनोपयात तच्छ्रुत्वा भगवद्वाक्यं नारदो मुनिरब्रवीत। नारदुवाच किं फलं किं विधानं च कृतं केनेतद्व्रतं तत्सर्वं विस्ताराद ब्रूहि कदा कार्यव्रतं प्रभो। श्रीभगवान् उवाच दुःखशोकादिशमनं धन्धान्यप्रवर्धनं सौभाग्यं सन्ततिकरं सर्वत्र विजयप्रदं यस्मिन् कस्मिन् दिने मृत्यो भक्तिश्रद्धा समन्विताः सत्यनारायणं देवं यज्ञस्य विनिशा मुखैः ब्राह्मणे वन्दस्यैव सहितो धर्मतत्पराः नैवेद्यं भक्तिदो दध्यात् सापदं भक्षमुत्तमम्
रम्भाफलं घृतं क्षीरं गोधूमस्य चूर्णकम् आभावेशालचूर्णं वा शर्करा वा गुडस्थिताः साबुदं सर्वभक्षणयामि शैकीकृतनिवेदयेत विप्राय दक्षिणां दद्यात् कथं त्वा जनयस्यः ततस्य बन्धवी साधो विप्रयस्य प्रतिभोजयेत प्रसादं भक्षेद भक्त्या नित्यगीतादिकं चरेत तथा स्वगृहं गच्छेत सत्यनारायणस्मरणम् एवं कृते मनुष्याणां वाञ्छा सिद्धिर्भवेद्ध्रुवं विशेषतः कलियुगे लघुपायस्तु भूतले। बोले सत्यनारायण भगवान की जय। दाता एक राम राजा भिखारी सारी दुनिया राम एक देवता पुजारी सारी दुनिया श्री गणेशाय नमः। श्रुत उवाच अथान्यत संप्रवक्ष्यामि कृतं येन पुरा द्वैजः काशित काशीपुरे रम्ये हैषेद् विप्रोति निर्धनः क्षुतरभ्यां व्याकुलो भूत्वा नित्यं प्रभामभूतले दुःखितं ब्राह्मणानां दृष्ट्वा भगवान् ब्राह्मणप्रियाः वृद्धब्राह्मणरूपस्थं पाप्रयक्षध्वजमादरात् किमर्थं भ्रमसे विप्रं महिं नित्यं सुदुःखितः तत्सर्वं श्रोतुमिच्छामि कथयत्तं द्विजसत्तमम्। ब्राह्मणवाच ब्राह्मणोऽति दरिद्रोऽहं भिक्षार्थं वैभ्रमेमहि उपायमिति जानासि कृपया कथय प्रभो। वृद्धब्राह्मणवाच सत्यनारायणो विष्णु वाञ्छितार्था फलप्रदाः तस्य तं पूजनं विप्राः कुरुष्व व्रतमुत्तमं यत् कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः। विधानं च व्रतस्यापि विप्राय भाष्य यत्नतः सत्यनारायणो वृद्ध सत्रैवान्तर्धीयत तद्व्रतं संकरिष्यामि यदुक्तं ब्राह्मणेन वै। सञ्चिता विप्रासौ रात्रौ निद्रां न लब्धवान् ततः प्रातः समुत्थाय सत्यनारायणं व्रतं करिष्ये सङ्कल्प्यं भिक्षार्थं गतद्विजाः। तस्मिन्नेव दिने विप्राः प्रचुरं द्रव्यमाप्तवान् तैनेप्सा बन्धुभिः साधु सत्यस्य व्रतमाचरत सर्वदुःखविनिर्मुक्ता सर्वसम्पत्समान्वितः बभूव सा द्विजश्रेष्ठो व्रतस्यास्य प्रभावतः तथा प्रभातिकालं च मासि मासि व्रतं कृतम् एवं नारायणोक्तं नारदाय महात्मने मया तत्कथितं विप्रा किमन्यात् कथयामि वाह। ऋषियाऊचुः तस्मादब्रवीच्छन्तु केन पृथिव्यां चरितं मुनेः तत् सर्वं श्रोतुमिच्छामः श्रद्धास्माकं प्रियायतेः। सूत उवाच शिरोधवं मुनिया सर्वे व्रतमेन कृतं भुवि एकदासु द्विजवरौ यथा विभावैस्तारैः बन्धुवेश्वाजने साधु व्रतं कर्तुं समोधिताः। एतस्मिन्नन्तरे काले काष्ठक्रेता समागतः बहिः काष्ठं च संस्थाप्य विप्रस्य गृहमयायोः तृष्णायां पीडितात्मं च दृष्ट्वा विप्रं कृतव्रतं प्राणप्रत्यं द्विजं प्राह किमिदं कृते त्वया कृतं किं फलमानोक्ति विस्तारात् वद मे प्रभो। विप्रोवाच सत्यनारायणस्येदं व्रतं सर्वेशितप्रदं तस्य प्रसादान् मे सर्वा धनधान्यादिकं महत् तस्मादेतद्व्रतं जात्वा काष्ठक्रेतातिहर्षितः पपोजलं प्रसादं च भुक्त्वा स नगरं ययोः सत्यनारायणं देवं मनसा इति चिन्तयत्। काष्ठं विकृतो ग्रामे प्राप्यते च दिनं तैनेप्सतदेवस्य करिष्ये व्रतमुत्तमं सञ्चिताय मनसाः काष्ठं धृत्वा तु मस्तके जगां नगरे रम्ये धनीनानां यत्र संस्थितिः तादिने काष्ठमूल्यं च द्विगुणं प्राप्तवानसौः तथापसन्निधियाः सुपक्यं कदलीफलं शर्कराघृतदुग्धं च गोधूमस्याचूर्णकं कर्तव्यकत्रदाब्दं च धृत्वा स्वगृहं ययो ततो बन्धून् समाहूय चकारविधिनावृतं तद्व्रतस्य प्रभावेण धनपुत्रान्वितो भवत्।
यह लोके सुखम भुक्त्वा चांते सत्यपुरम यो। बोले सत्यनारायण भगवान की जय। सीताराम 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 कहिए, जहीं विधि राखे राम तहीं विधि राहिए। मुख में हो राम नाम से राम सेवा हाथ में, तू अकेला नहीं प्यारे राम तेरे साथ में। श्री गणेशाय नमः। सूत उवाच पुनरग्रे प्रवक्षणयामि शृणुधव मुनिषत्तमः। पुराचलकामुको नाम निपासिन्न महामतिः। जितेन्द्रियः सत्यवादी देवालयं प्रदिने दिने दिनं दत्त्वा दुर्जानः सन्तोष्य सुधीभार्यः। तस्य प्रमुदा च सरोजवदना सदेः वज्रदेलानितीरे सत्यस्य व्रतमाचरतः। एतस्मिन्नन्तरे तत्रः साधुरेका समागताः। वाणिज्यायार्थबहुर्धनेनेके परिपूरिताः। नावं संस्थाप्य तं तीरे जगां नृपतिं प्रतेः। दृष्ट्वा सा व्रतेनुभूपं पापरियक्षाभिनियान्विताः। साधुरुवाच किमिदं कुरुते राजन भक्तित्यञ्चेत्साः। प्रकाशं कुरु तत्सर्वां श्रोतुमिच्छामि साम्प्रतं। राजोवाच पूजनं कुरुते साधु विष्णुरतुलतेजसाः। मृतं चास्वाजिने साधु पुत्राद्यावाप्ति काम्यायाः। भूपस्य वचनं श्रुत्वा साधु प्रवाच सादरं सर्वं कथय मे राजन्। करिष्येऽहं तवोदितं ममापि संतार्ति नास्ति। होतस्म जायते ध्रुवं ततो निवृत्तवणिज्यायात् छन्दो गृहमागताः। भार्याय कथितं सर्वं व्रतं सन्तादिदायकं। तदा व्रतं करिष्यामि यदा मे सन्तति भर्वेत। लीलावती प्राह पत्नीं साधु सा सत्तमः। एकस्मिन् दिवसे तस्याः भार्या लीलावती सतेः भर्तृयुक्तानन्दाः चिन्ताः भवद्धर्परायणाः। गर्भणे सा भवत तस्य भार्या सत्पुरुषा दताः। दशमे मासि वै तस्याः कन्यार्थमजायत। दिने दिने सा बब्धे शुक्लपक्षे धासुरीः नम्ना कलावती चेतिः। तन्नामकरणं कृतं। ततो लीलावती प्राह स्वामिनं मधुरं वचाः। न करोषि किमर्थं वै पुरा सङ्कल्पितव्रतं। साधुर्वाच विवाह समय तस्याः त्वस्या करिष्यामि व्रतं प्रिये। भार्या समाश्रवायस्य जगाम नगरं प्रदेः। तथा कलावती कन्याः बावृधे प्रतवेश्वनिः। दृष्ट्वा कन्यां तथा साधु नगरे सखिवेशः। मन्त्रित्वा द्रुतं दूतं प्रियसा मास धर्मवित्। विवाहार्थं च कन्यायाः वरं श्रेष्ठं विचाराय तेनाजाप्तसिद्धोतौ सौ काञ्चनं नगरं ययोः। तस्मादेकं वणिक्पुत्रं समादयागतो हि सः। दृष्ट्वा तु सुन्दरं बालं वाणक्पुत्रं गुणान्वितं जाद्वीरबन्धुभिः साधु पतुष्टेन चेत्साः। दन्तवान् साधु पुत्राय कन्यां विधानताः। ततो भाग्यवशात् तेन विस्मृतं व्रतमुत्तमं। विवाहसमये तस्य सतेन तुष्टो भवत्प्रभु। ततः कालेन नीतो निजकर्म शारदाः। वाणिज्यायार्थ तथा शीघ्रं जमात्रसहितो वणिक रत्नसारपुरे रम्ये गत्वा सिन्धु समीपताः। वाणिज्यमाकरोत् साधुजार्मात्रस्धीमतः सः। तगतो नगरे रम्ये चन्द्रकेतो नृपयाश्च। एतस्मिन्नेव काले तु सत्यनारायण प्रभु पृष्ठप्रतिज्ञामालोक्य शापं तस्मै प्रदत्तवान्। दारुणं कठिनं चास्वं महत्त्वं भविष्यति। एकस्मिन् दिवसे राजो धर्मादाय तिस्कराः तत्रैव चागच्छचौरोः वाणिज्ञयत् समिष्टितोः। तत्पश्चात् धावकान् दूतं दृष्ट्वा चेत्सः धनं संस्थाप्य तत्रैव सा तु शीघ्रमलिचितः। ततो दूता समायाता यत्र सद्यः वणिक दृष्ट्वा धनं तत्र वधमानितो वणिक्षितोः। हर्षेण धामानश्च रोषो नृपसमीपतः। तस्क्रोधो समानीतो विलोकायाप प्रभो। राजा जाप्तः तदा शीघ्रं द्रवधवा तुतो अष्टाब्दो तो महादुर्गे कारागारे विचारतः। मया तदेवस्य न श्रुतं कस्योर्वशाः। अथ स तयोर्धनं राजः घृतं चन्द्रकेतुनाः। तस्यापाशितयो गृहे भार्या चैवातिदुग्धाः। चौरेहणं पैतं सर्वं गृहे आश्चितं ददम्। आदिव्याधिसमायुक्ताः क्षुत्पाशातिदुग्धाः अन्नचिन्ता पुरा प्रभां च गृहे गृहे। कलावती तु कन्या ब्रह्मं प्रतिभातरम्। एकस्मिन् दिवसे यातः सिद्धार्थमन्दिरं गत्वा पश्यत् व्रतं तत्र सत्यनारायणस्य उपविश्य कथं श्रुत्वा वरं प्रार्थितवत्यापि प्रसादभक्षणं कृत्वा एव रात्रिगृहं प्रदेः। माता कलावती कन्यायां कथयामास प्रेमतः। पुत्री रात्रौ स्थिता कुत्र किं ते मनसि वर्तते। कन्या कलावती प्राह मातरं प्रति
सतपरम द्विजालव्रतम तदृष्टिं वाञ्छितसिद्धिदं तच्छ्रुत्वा कन्याका वाक्यं व्रतं कर्तुं समुदिताः सावधानगुणिवार्याः सत्यनारायणस्य व्रतं चक्रे सैव साधुभिबन्धुभिः स्वाजिनैः सह भारतीयमातरो क्षिप्रमागच्छेतं समास्त्रियम् अपराधं च मे भारतो जर्मातु चन्तु महर्षि वृतानेन तुष्टौ सौ सत्यनारायण पुनः दर्शयामा स्वप्नमे चन्द्रकेतौ नृपोत्तमं बन्धिनो मोचाय प्रथमज्ञो नृपसन्तमं धीयं धनं च तत्सर्वां गृहीतां यत् त्वयाधुनाः नेचत्वं नास्यामि स्वराज्यधनपुत्रकम् एवमाभास्य राजनं ध्यानगम्यो भवत्प्रभो तथा प्रभासमे राजा च सूर्यने सह उपविश्य सभामध्ये प्राह स्वप्नं जनं प्रति बद्धो महाजनो शीघ्रमोचतो वणिक्तोः राजोवचा श्रुत्वा मोचित्वा महाजनोः समानीय नृप्सायाग्रेः प्राहुः सते विनयान्विताः आनीतो धोबणिकपुत्रो मुक्तो निकालबन्धनात् ततो महाजन नत्वाः चन्द्रकेतुं नृपोत्तमम् अश्वरान्तो पूर्ववृत्तनतं नुस्तुर्व्यल्लवो राजा वृक्षतो बेचा बचा प्रभास सादरम पता कब बन बाबा ना माने कई हाथ की 11 बना ले है ना। राजा वृक्षो विश्ववच प्रभास सादरम दैवात् प्राप्तं महादुर्गमिदानीं नास्ति वै भयं तदा निकटसन्त्याग्यं क्षरकर्माधिकार्यत वस्त्रालङ्कारकं दत्त्वाः पाति परितोष्य नृपाश्चितौः पुरस्तत्य वणिक्पुत्रोः वाचसा तोषद्भिषं पुरा नीतं तु द्रव्यं द्विगुणकृतदन्तवान् प्रवाच्या ततो राजा गच्छ साधो निजाश्रमं राजानां प्राणपन्त्याः घनतव्यं तत्प्रसादिताः इति उक्त्वा तौ महावैश्व जग्मतुं स्वगृहं प्रति बोले सत्यनारायण भगवान् की जय। मंगल भवने मंगल हारी द्रवहु सुदशरथ अजर बिहारी श्री गणेशाय नमः। सुदोवाच यात्रं तु कृतवान् साधुर्मङ्गल्यान् पूर्विकां ब्राह्मणेभ्यो धनं दत्त्वा ददातु नगरं ययो यद् दूरे गते साधो सत्यनारायण प्रभो जेज्यासं कृतवान् साधो किमचितौ नोषितं ततो महाजनो मनतो हेल्या च प्रियस्संवै कथं पृष्यडवोदण्डिर्मूत्रं नेतुं किमेषशीलतापात्रादिकं चैव वर्तते तरणा मम निष्ठुरं च वचा श्रुत्वा सत्यं भवति ते वचाः एवमुक्त्वा कथा शीघ्रं दण्डे तस्य समीपतः कियद्दूरे ततो गत्वा स्थिता सिन्धो समीपतः गते दण्डिने साधुश्च कृतनियतक्रियस्तदाः उचितं तरणे दृष्ट्वा विस्मयं परमं ययोः दृष्ट्वा लताधिकं चैव मूर्छितोऽन्यपतद्भुवेः लब्धसंयोगवणिक्पुत्रः सतसृच्यन्तान्वितो भवत् तदा तु दुहिताकान्तवचनं चेदमब्रवीत् किमर्थं कृते शोकाशापोदन्तस्य जन्दिनाः शक्यते तेन सर्वं हि कर्तुं चात्र न संशयः अथ सत्यशरणं यामो वाञ्छितार्थो भविष्यति जमातु वचनं श्रुत्वा तत्सङ्काशं गच्छदाः दृष्ट्वा च दन्दिनं भक्त्वा नत्वा प्रवाच सादरम् क्षमस्वं चापराधं नियुक्तौ तौ सन्धिनोः एवं पुनः पुनः नत्वं महाशोकाल्को प्रवाच विष्णुं दण्डे विलपन्तं विलोक्य च मारुदिशूर्वाक्यं मम पूजा बहिमुखाः ममाज्या च दुर्बुद्धे लब्धं दुःखं महोर्मुर्हो तच्युत्वा भगवद्वाक्यम् स्तुतिं कर्तुं समुद्धताः न साधुर्वाच त्वेन माया मोहिताः सर्वे ब्राह्माध्यासितदिवोकसाः न जानन्ति गुणान् रूपं तव स्यार्मिदं प्रभो मूढोऽहं त्वं कथं जाने मोहितो सतो मया या श्रीपूजस्यामि तद्भावविस्तारे पुराविन्तं च तत्सर्वां त्राहि मां शरणागतं श्रुत्वा भक्तियुक्तं वाक्यं पौत्रिको जनार्दनः वरं च वाञ्छितं दन्तव तत्रैवान्तर्गते हरिः ततो नावं समारुह्य दृष्ट्वा व्रतपूरितं कृपया सतदेवस्य सफलं वाञ्छितं मम इति उक्त्वा स्वजने साधु पूजां कृत्वा तब्धिः हर्षेण च भूतपूर्णाः सतदेवा प्रसादताः नावं संयोजने सुदेशगमनं कृतं साधुजार्मात्रं प्राह पश्यतु पुरीं मम दूतं च प्रियसामास निजविन्तस्य रक्षकम् ततौ सौ नगरं गत्वा साधुभार्यविलोक च प्रवाच वाञ्छितं वाक्यं नत्वा वदजलिसुधाः निकटे नगरस्यैव जमात्रसहितो वणिक आगतो बन्धुर्वर्गस्य विन्तस्य विधियुक्ताः श्रुत्वा दूतमुखाद्वाक्यं महर्षवती सतीः सत्यपूजां तथा कृत्वा प्रवाच तञ्जाप्रतिः
व्रजाम शीघ्रं गच्छे साधुर्सन्दर्शनाय च मातृवचा श्रुत्वा व्रतं कृत्वा समाप्य च प्रसादं च प्रत्याजय गता सापि पतिं प्रतेः तेन रुष्टाः सतदेवो भर्तारं तरणे तथा संहृत्यं च धने साधो जले तस्यापमतिजायत तथा कलावती कन्यानाभिलोकन प्रतिमा शोकेन महता तत्र रुदन्ति चापतद्भिः दृष्ट्वा तथा विधां नावं कन्यां च विदुक्ता मा एतेन मनसा साधुक्यमश्चार्यमिदं भवेत् चिन्तयामानश ते सर्वे प्रभुस्तरिवाहकातो लीलावती कन्यां दृष्ट्वा सा विलालाभवत् दुःखेन भर्तारं चेदम् अब्रवीत् इदानीं नौकाया साधु कथं सौभुलच्युताः न जाने कस्य देवस्य हेल्या च विसारिताः सत्यदेवस्य महात्मन्यं जातुं वाक्येन सखिदेः इत्युक्त्वा विलालापैव तदा अस्य स्वजने सह ततो लीलावती कन्यां कृत्वा रोधः तदा कलावती कन्याः नष्टे स्वामिनि दुःखिताः घृत्वा पादुके तस्यानुकन्तुं च मनोदधेः कन्याया स्वचैतं दृष्ट्वा सभार्य सज्जनो वणिकातिशोकेन सन्ततसृचिन्तामास धर्मभित ऋतं वा सत्यदेवेन बृहन्तो सत्यमयायाः सत्यपूजां करिष्यामि द्रव्याविस्तारे सर्वान् समाहूय गतित्वं मनोरथं मानत्वा च दण्डवद्भूमौ सत्यदेवं पुनः पुनः तत्सन्तुष्टा सत्यदेवो दीनानां परिपालकः जगाद्वशिनं चयन प्रिया भक्तवत्सलाः तय कृत्वा प्रसादं ते कन्या दृष्टुं समागताः द्रष्टुं समागताः ततो दृष्टो भवतस्याः कन्यकाया प्रतिदुरोमा गृहं गत्वा प्रसादं ते भुक्त्वा सेच्येत् पुनः लब्धवर्ति सुधासाधो भविष्यन्ति न संशयः कन्यका तादृशं वाक्यं श्रुत्वा गगनमण्डलात् क्षिप्रं तदा गृहं गत्वा प्रसादं च भूषः पश्चात् सा पुनरागत्य ददर्शवचनं प्रतिमा तदा कलावती कन्या जगात् पितरं प्रति इदानीं च गृहं याहि विलम्बनां कुर्षे कथयं तच्छ्रुत्वा कन्याका वाक्यं सन्तुष्टो भूतगणेशुधाः पूजनं सत्यदेवस्य कृत्वा विधिविधानदाः धनुर्बन्धुर्गणे साधु जगां निजमन्दिरं पौर्णमास्यं च सङ्क्रान्तो कृतवान् सत्यस्य पूजनं ये लोकेशकं मुक्त्वा चान्ते सत्यपुरं ये बोले सत्यनारायण भगवान की जय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् श्रीगणेशाय नमः श्रुतवाच अथान्ययास्य प्रवक्ष्यामि शृणुध्वं मुनिषत्तमः आसिक्तुं निजो राजा प्रजापालं तत्पराः प्रसादं सत्यदेवस्य ते गत्वा दुःखं वापसः एकदा सावनं गत्वा त्वाबुधं बहु विधान पशून् आगतवटमूलं च दृष्ट्वा सत्यस्य पूजनं महागोपाः कुर्वन्तः सन्तुष्टाः भक्त्युक्तवासबन्धवाः राजा दृष्ट्वा तु दर्पेण नागतो नाम सः ततो गोपगणाः सर्वे प्रसादं प्रसन्धिनो संस्थाप्य पुनरागत्य भुक्त्वा सर्वोऽथो सिद्धं तदा प्रसादं सत्याजं राजा दुःखं वापसः तस्य पुत्रशतं नष्टं धनधान्यादिकं च यत् सतदेवेन तत्सर्वं नाशितं मम निश्चितम् अत सत्रैव गच्छामि यत्र देवस्य पूजनं मनसा तु विनिश्चितो गोपालसन्निनोः तदसौ सतदेवस्य पूजां गोपगणेशः भक्ति श्रद्धा निवतो भूत्वा चकार्दीनान् नृपाः सतदेव प्रसादेन धनपुत्रान्वितो भवत् ये लोकेशकं भुक्त्वा चान्ते सत्यपुरं ययो या इदं कुर्ते सत्यव्रतं परमं दुर्लभं मां शृणो च कथं पुण्यं भक्तियुक्ता फलप्रदां मां धनधान्यादिकं तस्य भविष्यत् प्रसादताः दरिद्रो लभते विनता बदनो मच्यत बन्धनात् भीतो भयात् प्रमोच्यत सत्यमेव न संशयः क्षिप्तं च फलं भुक्त्वा चान्ते सत्यपुरं म्रीत वाकथितं विप्राः सत्यनारायणामृतं यत् कृत्वा सतगेभ्यो मुक्तोऽति मानवाः विशेषतः कलियुगे सत्यपूजा फलप्रदाः केचित् कालं वदिष्यन्ति सत्यमिशं त्वमेव च सत्यनारायणं केचित् सत्यदेवं तथा परे नानारोपधरो भृत्वा सर्वेषां सत्यप्रदं भविष्यन्ति खलु सत्यव्रतरूपी सनातनाः श्रीविष्णूनामृतं रूपं सर्वेषां सत्यप्रदं या इदं पठते नित्यं शृणोतु मनुष्योत्तमः तस्य नाशन्ति पापानि सत्यदेवा प्रसादिताः व्रतं यास्तु कृतं पूर्वं सत्यनारायणस्य तेषां त्वत्पर्यन्मानि कथयामि मुनीश्वराः सदानन्दो महाप्रजा सुदामा ब्राह्मणो ह्य भूत तस्मिन् जन्मांसदे कृष्णं ध्यात्वा मोक्षं वापः काष्ठभारवहो विलोको राजो प्रभुवा तस्मिन् जन्मांसे रामं सेव्यं मोक्षितिकां वैवल्कामुखो महाराजो नृपोदसार्थो भवत् श्रीरङ्गनाथं सम्पूज्य श्रीवैकुण्ठं तदागमत् धार्मिकः सत्सन्धस्य साधो मोर ध्वजो भवत् देहार्धक्रयकच चित्वा धृत्वा मोक्षं वापः तुङ्गध्वजो महाराजा स्वयं भुवो भवत् किल सर्वं भगवतं कृत्वा श्रीवैकुण्ठं तदागमत् बोले सत्यनारायण भगवान की जय।
नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्।